Sarvadharman Parityaja. Yeah, and that and the next one. Fourth one. Sarvadharman. Next Yeah. one And we also. went to Patram Pushpam also, right? Patram Patram Pushpam. Pushpam Yes. also, yeah. Yeah. Okay. Yeah. Yes. So shall we review once or? நான் ஃபர்ஸ்ட் நான் வந்து டீச் பண்ணிட்டு கிளம்புறேன் நான் பூஜை Okay, right. அப்புறமா நீங்க ஒண்ணா Yeah. பண்ணிட்டு So we'll go to the next one. Yeah. Is it completed, Sai Prashanti, Patram Pushpam? We finished, right? yes Yeah. we Yes, completed. yes. Yeah, we completed. And this is Brahmarpanam Brahmahavi. Yeah, next shlokam is. Next Oh, sloka. I didn't know it is in Bhagavad Gita. Yeah. This is also from, and Aham Vaishva is also from Bhagavad Gita. Okay, nice. I didn't know it was from Bhagavad Okay, we Gita. can get started. Yeah. Yeah. We'll do 3 ohms and we can get started. Yeah. Om. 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 So this one, checking if we should go through or we can just chant and let him correct, and maybe we can go to the next one, because this one everyone will mostly know, right? Yes, we can chant once. We can start. Like Shravani ji, you want to start? Yeah, let Guru start from one. Okay. Like, நீங்க ஒரு தடவை சொல்லிருங்க. Okay. Yeah. Okay. he will continuously chant. ब्रह्मार्पणं ब्रह्म हविः ब्रह्माप्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. Okay. Shall I start? Yeah. Okay. ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. ब्रह्मार्पणं ब्रह्म हवे ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना. Okay, va? Okay. Yeah. Next one. Yeah. यत्करोषि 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 यदश्नासि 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 यदस्नासि यदस्नासि यदश्नासि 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 यज्जुहोषि ददासि यत् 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 यज्जुहोषि ददासि यज्जुहोषि गुरु
यज्जुहोषि ददासि यत् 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 यत्पश्यसि यत्तपस्यसि यत्पत्स्यति यत् यत्पश्यसि यत्पस्यसि यत्पस्यसि यत्पश्यसि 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 कौन्तेय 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 तत्कुरुष्व तत्कुरुष्व is that kurushva or kurusya guru? कुरुष्व वा Wow, okay. तत्कुरुष्व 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 मदर्पणम् मदर्पणं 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 मदर्पणम् यत्करोषि यतस्नासि यज्जुहोषि ददासि यत् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्करोषि यदस्नासि यज्जुहोषि ददासि यत् यत्करोषि यदस्नासि यज्जुहोषि ददासि यत् यत्करोषि यदश्नासि यद्घोषि ददासि यत् यत्करोषि यदश्नासि यद्घोषि ददासि यत् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् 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 यत्करोषि यतस्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम्
यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् நெக்ஸ்ட்ல போலாமா இல்ல வெயிட் பண்ணலாமா வாழ்க்கலாம்? So should we wait for next sloka or should we complete this sloka because a lot of people are missing today, right? Yeah, anyhow, this is also little difficult, right? We'll practice this. Okay. So we'll practice until this sloka then. ஓகே. Okay. பிராக்டிஸ் பண்றேன். நாங்க practice பண்ணிக்கிறோம். ஓகே. ஓகே. பாப்போம். அந்த ஏப்ரல் 26th மட்டும் நீங்க அது நாள் நல்லா இருக்கான்னு பார்த்து சொன்னா போறோம். ஓகே, நான் பாத்துறேன். ஓகே, ரைட். சாய்ராம். சாய்ராம். We'll practice from first itself. We'll go one by one. All the 8 slokas till now. Just once, no? Once. Huh? One time, once. One time, just one time, yeah. Okay. Yeah. Purushassa parah Ravani, so you're muted. Muted. You're on mute for some reason, yeah. Sorry. पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् Purushassa parappartha. All each one. That's all. okay. That's okay. Yeah, go ahead. Yeah. Purushassa parappartha bhaktya labhyastvανanyaya यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् पुरुषस्य परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः
सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्मानि प्रयतात्मनः अश्नामि अश्नामि yeah. तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। I think here it's prayachati, right? ಇಲ್ಲ ಪ್ರಯಚ್ಛತಿ I mean in that's Sanskrit. ಪ್ರಯಚ್ಛತಿ only, yeah. Oh, okay. प्रयच्छति It's looks like that, yeah. In Hindi it looks like that, yeah. We need to ask them, yeah. प्रयच्छति पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्यपहृतम् अश्नामि प्रयतात्मनः। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं
ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम् We are almost at time, so we'll stop here. Mm. And I don't know how many people will be there next week also, right?